ओं मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु पाञ्चमिकप्रकरणम् अथवा भवनाद्यर्थकप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र तृतीयः पाठः गतपाठः प्रवृत्तः। अस्मिन् तृतीये पाठे तत्र वयं सर्वादौ समां समां विजायते इति सूत्रं पठितवन्तः। तत्र यलोपः अवशिष्टविभक्तेः अलुक् च पूर्वपदे निपात्यते। नाम समायां समायां ख इत्यवस्थायां पूर्वपदं यद्भवति समायाम् इति द्वित्वानन्तरं च यल्लब्धं भवति तत्र यः यकारः भवति तस्य लोपः अवशिष्टायाः च विभक्तेः अलुक् निपात्यते। ततः परं तत्र समां समीना गौः इति रूपम् अस्माभिः साधितं खप्रत्यये सति। समां समीना सा या एव प्रतिवर्षं प्रसूयते इति तत्र तस्य उदाहरणम् अस्माभिः दृष्टं। प्रतिवर्षं यस्याः प्रसवः भवति सा समां समीना। ततः तत्र वार्तिकं पठितं। खप्रत्यय अनुत्पत्तौ यलोपो वा वक्तव्यः। नाम यस्मिन् पक्षे विकल्पेन खलु तद्धितप्रत्ययाः भवन्ति, पक्षे वाक्यमपि भवति, अतः वाक्ये विकल्पेन यलोपः अत्र वक्तव्यः। समां समां विजायते इत्यपि भवति, समायां समायां वा विजायते इत्यपि प्रयोगः भवति इति तत्र अस्माभिः सविस्तरं पठितं। ततश्च तत्र अद्यश्वीनावष्टब्धे इति सूत्रं पठितम्। अद्यश्वो वा विजायते अद्यश्वीना वडवा। अद्यश्वस् इति अव्ययद्वयसङ्घातात् खप्रत्ययः भवति इति भावः। आसन्नप्रसवा इत्यर्थः इति तत्र पठितम्। ततश्च केचित्तु विजायते इति नानुवर्तयन्ति अद्यश्वीनं मरणम् आसन्नम् इत्यर्थः। अद्यश्वीनम् इत्यादीन् प्रयोगान् अपि केचन साधयन्ति इति भावः। समीचीनम्। ततः आगवीनः इति सूत्रम् अस्माभिः पठितम्। आङ् पूर्वाद् गोः कर्मकरे खप् प्रत्ययो निपात्यते। गोः प्रत्यर्पणपर्यन्तं यः कर्म करोति सः आगवीनः इति उदाहरणम् अस्माभिः पठितं। ततः तत्र अग्रिमं सूत्रं पठितम् अनुग्वलङ्गामि। अनुगुगोः पश्चात् पर्याप्तं गच्छति सः अनुगवीनः भवति। अनुगवीनः गोपालः भवति इति अनुगवीनः इति रूपं च अस्माभिः तत्र साधितं। ततश्च अध्वनो यत्खौ इति सूत्रम् अग्रिमम् अस्माभिः तत्र पठितं। तत्र अध्वानम् अलं गच्छति इति अध्वन्यः यत् प्रत्ययपक्षे अध्वन्यः इति प्रयोगः भवति, कप्रत्ययपक्षे अध्वनीयः इत्यपि प्रयोगः भवति। सम्यक्। ततः नाम अत्र रूपद्वयेपि क्रमशः टिलोपविधायकं सूत्रं यदस्माभिः पूर्वं पठितं तत् स्मारितं ग्रन्थकारेण। तत्र अध्वन्यः अध्वनीनः इति प्रयोगद्वयं तत्र अस्माभिः साधितं। ततश्च व्याख्यायां गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः इत्थं पठिता। अध्वानमलं गच्छति इति तदनन्तरमुक्तम् अलङ्गामीत्यनेन विग्रहेतु
अध्वनोऽलङ्गामीत्येव विग्रहः इति तत्र पठितम्। अलङ्गामि इत्यनेन विग्रहे सति तु अध्वनः अलङ्गामि इत्येव विग्रहः तत्र उच्यते। नाम विग्रहभेदः तत्र कश्चन उक्तः तावदेव इति एतावान् विषयः अस्माभिः गते पाठे पठितः। अयञ्च तद्धितेषु पाञ्चमिकप्रकरणस्य तृतीयः पाठः अस्माकं क्रमे प्रवृत्तः। अधुना तावत् पाञ्चमिकप्रकरणस्यास्य अस्माकं क्रमे तत्र चतुर्थः पाठः आरब्धः भवति। तत्र चतुर्थे पाठे अस्मिन् अस्माभिः अग्रिमं सूत्रं पठनीयं वर्तते। तच्च एवम् अभ्यमित्राच्छ इत्यस्ति सूत्रम्। तत्र सूत्रस्य पदच्छेदः आदौ द्रष्टव्यः वर्तते। सूत्रे प्रथमं पदम् अभ्यमित्रात् पञ्चम्यन्तं भवति। पञ्चमी विभक्तेः एकवचनान्तम् इदं रूपं भवति। ततः छ इति लुप्तप्रथमान्तं, नाम तत्र लुप्तप्रथमाकं भवति, प्रथमा लुप्ता भवति, प्रथमायाः तत्र लोपः जातः भवति। च इति अव्ययपदं तु भवत्येव। सम्यक्। तत्र किं किम् अनुवर्तते इति द्रष्टव्यं। तत्र तत्र एतद् अध्वनो यत्खौ इत्यस्मात् सूत्रात् यत्खौ, अनुग्वलङ्गामि इत्यस्मात् सूत्रात् अनुग्वलङ्गामि इत्यस्मात् अलङ्गामि इत्यनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इत्येतानि च सूत्राणि अत्र अनुवर्तन्ते। सम्यक्। ततः तत्र सूत्रस्य अर्थः अस्माभिः द्रष्टव्यः वर्तते। व्याख्यात्र वक्ष्यते, परन्तु सूत्रस्य अर्थस्य करणात् पूर्वं तत्र अमित्रशब्दस्य अर्थम् आदौ कथयन् अस्ति। कथयति अमित्रः शत्रु, तम् अभिमुखः भूत्वा इत्यर्थे लक्षणेनाभिप्रति आभिमुख्ये इति अव्ययीभावे अभ्यमित्रशब्दः, अव्ययीभावे सति तत्र अभ्यमित्रशब्दः सिद्ध्यति इति भावः। सम्यक्। अग्रे कथयति तस्मात् अलङ्गामि इत्यर्थे, अलङ्गामि इत्यस्य च अर्थः पूर्वम् अस्माभिः दृष्टः, एवं खलु। तत्र अनुग्वलङ्गामि इत्यत्र दृष्टः। सम्यक्। तस्मात् अलङ्गामि इत्यर्थे छप् प्रत्ययः स्यात्, छः इति प्रत्ययः भवति इत्यर्थः। सम्यक्। तत्र व्याख्यायां मूले पश्यन्तु, चात् यत्खौ, नाम छप् प्रत्ययस्तु भवत्येव, चकारात् प्रकृते यत्खौ इत्येतौ प्रत्ययौ अपि भवतः, यत् प्रत्ययो अपि भवति, खप् प्रत्ययः अपि भवति इति भावः। सम्यक्। ततः तत्र अग्रे उच्यते, अग्रे सूत्रम् अत्र नैव, उदाहरणानि मूले उच्यमानानि वर्तन्ते। आदौ छप् प्रत्ययस्य पक्षे उदाहरणम् उच्यते, अभ्यमित्रीयः इति। एवं किल। तत्र अभ्यमित्रम् अलङ्गामि इति अस्य विग्रहः कर्तव्यः। नाम वीरतापूर्वकं शत्रोः सम्मुखीकरणं करोति इति भावः, नाम शत्रोः सम्मुखे तिष्ठति इति भावः। अतः अभ्यमित्र छ तस्य स्थाने इ आदेशः, यस्येति चैत्यनेन अभ्यमित्र इत्यत्र अकारलोपः, अभ्यमितृ ईय, अभ्यमित्रीय, ततः सुप्रत्ययः सस्य ऋत्वविसर्गे सति अभ्यमित्रीयः इति रूपं सिद्धं भवति। अभ्यमित्र्यः इत्यस्ति अग्रिमम् उदाहरणम्। तत्र पश्यन्तु, नाम यत्खौ इत्यनयोः अपि अनुवर्तनं स्वीकृतं खलु। तर्हि यत् प्रत्ययपक्षे अभ्यमित्र्यः, तत्र
अभ्यमित्रशब्दात् यत् भवति यस्य चेत्यनेन तत्र अकारस्य लोपः भवति। अभ्यमित्र य अभ्यमित्र्य सुप्रत्ययः सस्य रूपे विसर्गे सति अभ्यमित्र्यः इति रूपं सिद्धं भवति। सम्यक्। ततश्च अभ्यमित्रीणः खप्रत्ययपक्षे अभ्यमित्रीणः इति रूपं भवति। खस्थाने ईनादेशः अलोपः अभ्यमित्रीण णत्वं भवति। अभ्यमित्रीण सुप्रत्ययः सस्य रूपे विसर्गे सति अभ्यमित्रीणः इति रूपं तत्र सिद्धं भवति। समीचीनं। ततः तत्र अस्मिन् सूत्रे मूले किमुक्तम्? अमित्राभिमुखं सुष्ठु गच्छति इत्यर्थः। नाम एतेषाम् उदाहरणानां त्रयाणामपि उदाहरणानाम् अर्थः कः सम्भवति तद् अत्र उक्तवान् अस्ति। एवं किल? नाम अमित्राभिमुखम्, अमित्रः नाम शत्रुः इति उक्तं खलु, तस्य अभिमुखं नाम तस्य पुरतः सुष्ठु गच्छति, सम्यक्तया गच्छति, तस्य भीत्यादिकम् उत्पादयति इति वा, सः अभ्यमित्रः भवति इति भावः। समीचीनं। ततः तत्र अग्रे कथयति। अग्रिमं सूत्रम् अस्ति, तत् वयं पश्यामः अधुना। सूत्रं वर्तते एवं: गोष्ठात् खञ् भूतपूर्वे इति। तत्र सूत्रे त्रीणि पदानि सन्ति। गोष्ठात् इत्येकं, पञ्चम्यन्तं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति। खञ् इति द्वितीयं पदं भवति, प्रथमान्तं, प्रथमा विभक्तेः एकवचनान्तं भवति। भूतपूर्वे इति सप्तम्यन्तं पदं भवति। पूर्वं भूतः भूतपूर्वः इति केवलसमासपठनवेलायाम् अस्य रूपस्य सिद्धिः अस्माभिः तत्र कृता आसीत्। प्रकृते तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इत्येते अनुवर्तन्ते। तत्र सूत्रस्य कः अर्थः व्याख्यातारं पश्यामः। तत्र कथयति: भूतपूर्वे इति प्रकृतिविशेषणम्। प्रकृतेः विशेषणम् इदं भवति किं? भूतपूर्वे इति। एवं किल? नाम यस्याः प्रकृतेः प्रत्ययः विधेयः वर्तते, तस्याः प्रकृतेः विशेषणम् इदं भूतपूर्वे इति भवति इति भावः। सम्यक्। प्रकृतेः एव प्रत्ययः विधीयते। कथयति अग्रे, सूत्रार्थं कथयति: भूतपूर्वार्थवृत्तेः गोष्ठशब्दात् स्वार्थे खः स्यात् इति वृत्तीकृतः। नाम खप्रत्ययः भवति इति वृत्तीकृतः, नाम वृत्तिग्रन्थस्य रचयितारः कथयन्ति इति भावः। वृत्तिकृतौ वृत्तीकृतः, एवं खलु? तत्र उदाह्रियते। किम् उदाहृतं पश्यन्तु। गोष्ठो भूतपूर्वः गौष्ठीनो देशः इति। नाम यत्र पूर्वं गावः उपविशन्ति स्म, तादृशः अयं देशः। कीदृशः? गौष्ठीनः इति। अतः तत्र गोष्ठ इति शब्दात्, गोष्ठात् खञ् भूतपूर्व इत्युक्तं खलु, गोष्ठ इत्यस्मात् शब्दात् खञ् इति प्रत्ययः भवति। आदिवृद्धिः तु तत्र भवत्येव, यतः खञ् इति ञित् वर्तते। अतः तत्र गौष्ठीन, ठकारोत्तरवर्तिनः अकारस्य लोपः भवति, गौष्ठीन इति रूपं सिद्धं भवति। सुप्रत्ययः सस्य रूपे विसर्गः सति गौष्ठीन इति रूपं सिद्धं भवति।
एवं खलु। ततः तत्र अग्रे उच्यते। किम् उच्यते इति चेत् सूत्रम् अस्ति। अस्मिन् सूत्रे तु एतावानेव विशेषः आसीत्। सूत्रमस्ति अश्वस्यैकाहगमः इत्यस्ति। सूत्रस्य पदच्छेदः द्रष्टव्यः। अश्वस्य इति षष्ठ्यन्तं वर्तते, षष्ठीविभक्तेः एकवचनान्तं वर्तते। एकाहगमः इति तत्र प्रथमान्तं वर्तते, प्रथमाविभक्तेः एकवचनान्तं वर्तते। तत्र गोष्ठात् खञ् भूतपूर्व इत्यस्मात् सूत्रात् खञ् इत्यनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इत्येते च अधिकाराः अत्र लभ्यन्ते। सम्यक्। सूत्रस्य अर्थः अवलोक्यताम्। व्याख्यात्र उच्यमानः वर्तते। कथयति एकाहगमशब्दं व्युत्पादयति इति। एकाः नैव ततः पूर्वं सूत्रार्थः खलु उक्तः, तत् पश्यन्तु। अश्वशब्दात् षष्ठ्यन्तात् कीदृशः अपेक्षितः? षष्ठ्यन्तः अपेक्षितः। एकाहगमः इत्यर्थे खञ् स्यात् इत्यर्थः। खञ् इति प्रत्ययः भवति इति तस्य अर्थः भवति। सम्यक्। अग्रे कथयति एकाहगमशब्दं व्युत्पादयति। नाम कोऽर्थः अस्य शब्दस्य? एकाहगम इत्यस्य शब्दस्य अर्थः कः इति चेत् तदेव एकाहेनेति। मूले पश्यन्तु, एकाहेन गम्यते। एकाहगमः अश्विनः अध्वा इति। एकाहेन, एकेन अह्ना इत्यर्थः, एकेन दिनेन इत्यर्थः। समासान्तत्वात् टच् भवति तत्र। एकाहेन, एकाः शब्दे, यथा सप्ताह इत्यत्र भवति तद्वत्। एवं खलु। एकाहेन गम्यते इति एकाहगमः, नाम एकेन दिनेन गन्तुं शक्यते, तादृशः अयम्। अध्वा अश्विनः अध्वा वर्तते, नाम अश्वेन एकेन दिनेन गन्तुं शक्यते। अश्वस्य उपरि आरोहणं कृत्वा एकेन दिनेन अयमध्वा अस्माभिः गन्तुं शक्यते, तादृशः अयम् अध्वा। आश्विनः अध्वा भवति इति भावः। सम्यक्। तत्र व्याख्याता कथयति अस्मादेव निपातनात् कर्मणि गमेरबिति भावः। कर्मणि गम् धातोः अप् इति भावः, अप् इति प्रत्ययः भवति इति भावः। एकाः गमः इत्यत्र एकाः इति उपपदपूर्वकात् गम् धातोः अप् इति प्रत्ययः निपातनवशादेव भवति अत्र। कर्तृकरणे कृताबहुलमिति समासः इत्यनेन सूत्रेण समासः अत्र भवति। एकाः अपि च गम इत्यनयोः। एवं खलु इति कथयति व्याख्याता। अश्वस्य इति कर्तृषष्ठी, सूत्रे अश्वस्य इत्यत्र कर्तृषष्ठी वर्तते इति भावः। सम्यक्। अश्विनोध्वा इति अग्रे कथयति अश्वेन कर्त्रा एकाहेन गन्तुं शक्यः इत्यर्थः। अश्वः यः कर्ता वर्तते तेन एकेन दिनेन एव गन्तुं शक्यते। इति उदाहरणस्य अर्थः भवति। अश्वशब्दात् अस्मिन् अर्थे खञ् प्रत्ययः भवति, आदिवृद्धिः भवति। आश्व ईन अलोपः, आश्व ईन, आश्वीन सुप्रत्ययः सस्य ऋत्वे विसर्गे सति आश्वीनः इति प्रयोगः तत्र भवति सिद्धः। सम्यक्। इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। इदानीम् अग्रिमं सूत्रं प्रविशामः। अग्रिमं च सूत्रं वर्तते एवं शालीनकौपीने अदृष्टाकार्ययोः इत्यस्ति। तत्र शालीनकौपीने
इति सप्तमी विभक्तेः एकवचनान्तं रूपं भवति। अदृष्टाकार्ययोः इति अपि तत्र सप्तमी द्विवचनान्तं रूपं भवति। एवं किल? तत्र पश्यामः, शालीनकौपीने इति सप्तम्यन्तं वा द्वितीयान्तं वा विग्रहं पश्यामः, सूत्रार्थानुसारमपि ज्ञास्यते। तत्र शालीनश्च कौपीनञ्च, शालीनकौपीनं तस्मिन् शालीनकौपीने इत्येवं रीत्या विग्रहः सद्यः भवतु। अदृष्टञ्च अकार्यञ्च, अदृष्टाकार्ये तयोः, अदृष्टाकार्ययोः इति इतरेतरयोगद्वन्द्वसमासः भवतु। प्रकृते गोष्ठात् खञ् भूतपूर्वे इत्यस्मात् सूत्रात् खञ् इत्यनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इत्येते च अधिकाराः अत्र अनुवर्तन्ते। सम्यक्। ततः सूत्रस्य अर्थः ज्ञातव्यः वर्तते। तत्र मूले उदाहरणानि एव दत्तानि इति भाति। अस्तु, सूत्रार्थं वयं पश्यामः। पश्यन्तु, तत्र शालीनशब्दः कौपीन इति च शब्दः यः खप्रत्ययान्तः वर्तते, तस्मात् अदृष्टार्थे नाम क्रमशः यथासङ्ख्यम् अदृष्टार्थे अकार्यार्थे च, अदृष्टार्थः यदत्र वाच्यः भवेत् अथवा अकार्यार्थः यदि वा तत्र वाच्यः भवेत्, तर्हि तत्र अनयोः शब्दयोः एतद् रूपे एव तत्र निपातनं भवति इति भावः। पश्यामः अग्रे किं कथयति। व्याख्यातारं पश्यन्तु। शालाप्रवेशम् अर्हति इति अधृष्टः इति, कूपावतरणम् अर्हति, कूपावतरणम् अर्हत्यकार्यं नाम कूपावतरणम् अर्हति अकार्यम् इति च अर्थे अयमेव तत्र सूत्रार्थः उच्यमानः वर्तते। इति च अर्थे नाम इति अर्थद्वये प्रथमः अर्थः कः? शालाप्रवेशम् अर्हति अधृष्टः इति, कूपावतरणम् अर्हति अकार्यम् इति च अर्थे शालाप्रवेशशब्दात् कूपावतरणशब्दाच्च, कस्मात् शब्दात्? शालाप्रवेश इति शब्दात्, कूपावतरण इति च शब्दात् खञ् प्रत्ययः भवति। खञ् इति प्रत्ययः अत्र भवति। सम्यक्। अग्रे पश्यामः। प्रवेशशब्दस्य अवतरणशब्दस्य च उत्तरपदस्य लोपे शालीनकौपीनशब्दौ निपात्येते इति भावः। सम्यक्। एवं किल? तर्हि तत्र नाम अत्र किञ्चित् अन्यविधः या व्यवस्था भवति ततः भिन्ना काचित् व्यवस्था अत्र वर्तते। एवं खलु? नाम प्रकृते शालीन अपि च कौपीन इत्यनयोः द्वयोः निपातनम् अत्र क्रियते इति भावः। मूले पश्यन्तु, शालाप्रवेशम् अर्हति शालीनः अधृष्टः। यः धृष्टः नास्ति, अधृष्टः वर्तते, धार्ष्ट्यं यः नाचरति सः अधृष्टः, सः शालाप्रवेशम् अर्हति। सः शालीनः अधृष्टः। तर्हि प्रकृते शालाप्रवेशशब्दात् खञ् प्रत्ययः भवति।
एवं खलु। अपि च कूपावतरणशब्दादपि खञ्, कूपावतरण इत्यस्य तु अग्रे द्रक्ष्यते उदाहरणं। तर्हि तत्र किमुच्यते, शालाप्रवेशशब्दे प्रवेशशब्दः यः वर्तते तस्य अवतरणशब्दस्य च उत्तरपदस्य लोपः भवति। पश्यन्तु, इतोपि सरलतया कथयामि। शालाप्रवेशशब्दात् तत्र खञ् प्रत्ययः भवति, सम्यक्। अधृष्टाकार्ययोः अर्थयोः गम्यमाने, सम्यक्। कूपावतरणशब्दादपि खञ् प्रत्ययः भवति। उभयत्रापि उत्तरपदं यद् वर्तते, शालाप्रवेश इत्यत्र उत्तरपदं किं, प्रवेश। कूपावतरण इत्यत्र उत्तरपदं किम्, अवतरण इत्यनयोः द्वयोः अपि लोपः भवति खञ् परतः। तर्हि किम् अवशिष्यते उभयत्र, शाला कूप। तर्हि शाला इत्यतः खञ् इति क्रियते यदि, तस्य ईन इति आदेशः भवति। शाला इत्यत्र यः लकारोत्तरवर्ती आकारः वर्तते तस्य लोपः भवति शाल ईन, शालीन इति रूपं सिद्ध्यति। ततश्च कूप ईन, ईन खञ् ङित् खलु, आदिवृद्धिः भवति। कौप ईन, पकारोत्तरवर्तिनः आकारस्य लोपः भवति। कौपीन इति च रूपं तत्र सिद्धं भवति। वा न वा इति तत्र इति भाष्ये उक्तं वर्तते। नाम भवताम् एषा विचिकित्सा स्यात् बुद्धौ, कथमेवम् अर्थः अत्र कल्प्यते भोः। सूत्रे तु शालाप्रवेशशब्दः एव नोक्तः, किञ्च कूपावतरणशब्दः एव नोक्तः। तर्हि कथमेवम् अर्थः अत्र आगतः वर्तते चेत् भाष्ये अयम् अर्थः स्फुटीकृतः वर्तते। तस्मादयम् अर्थः अस्माकं कृते अत्र लब्धः वर्तते इति भावः। समीचीनम्। अतः अत्र अस्माभिः विशेषः एषः सूत्रस्य अर्थः ज्ञातव्यः। अधृष्टः, न धृष्टः, अधृष्टः, अकार्यम्, अकार्यं नाम पापम्। एवं किल। अग्रे कथयति, अधृष्ट इति पश्यन्तु, अप्रगल्भः इत्यर्थः। यः अप्रगल्भः भवति, प्रगल्भः यः न भवति, अप्रागल्भ्यात् अन्यत्र गन्तुम् अशक्तः, शालाप्रवेशम् एव अर्हति यः सः शालीनः इति यावत् इति सूत्रस्य, अस्य उदाहरणस्य इतोपि सरलतया अस्माकं पुरतः अर्थस्य स्पष्टीकरणं कृतवान् व्याख्याता। समीचीनं। कूपपतनम् इति मूले पश्यन्तु, कूपपतनम् अर्हति इति कौपीनं पापं। तत्र मूले किम् उक्तं, कूपावतरणम् इति, परन्तु व्याख्यात्र किम् उक्तं, कूपावतरणं। मूले किम् उच्यमानमस्ति, कूपपतनं। तर्हि एवं चेत् पतनशब्दस्य तत्र लोपः भवति वा अवतरणशब्दस्य लोपः भवति। व्याख्याता कथयति कूपावतरणशब्दस्य विवरणमिदं, नाम कूपावतरणशब्दस्य इदं विवरणं, तच्च यद् भाष्ये उक्तं वर्तते तस्य इदं विवरणं। कूपशब्दः नरकाभिधायी, कूपशब्दः नरकार्थे अपि प्रयुज्यते। अतः तत्र उच्यते कौपीनं पापं। तस्य अर्थः कः उदाहरणस्य, नरकपतनसाधनम् अकार्यं पापम् इत्यर्थः। नरके एव पातयिष्यति, इदं पापम् इति अर्थः तत्र भवति। नाम अनयोः अर्थयोः एतौ शब्दौ रूढौ स्तः। शालीनशब्दः, कौपीनशब्दश्च। वस्तुतः सूत्रे अनयोः निपातनमेव कृतं वर्तते, परन्तु इतोपि अत्र प्राक्तनस्थितिः का भवति शब्दयोः, सा अत्र भाष्यकारेण अस्माकं कृते स्पष्टीकृत्य उक्ता वर्तते। शालाप्रवेशशब्दः भवति एकत्र, अपरत्र कूपावतरणशब्दः भवति। तत्र प्रवेशावतरणयोः इत्यनयोः उत्तरपदभूतयोः लोपः अत्र निपात्यते। खप्रत्ययश्च अत्र भवति। अधृष्ट अकार्य, अधृष्टार्थे अकार्यार्थे च इति भावः। सम्यक्। ततः अग्रे कथयति,
एतावान् नाम उदाहरणं यत् साधितम् अस्माभिः शालीनं कौपीनं तयोः यावान् विशेषः सः तु अत्र ज्ञातः पठितः च। अग्रे पश्यन्तु किं कथयति। ननु पुरुषलिङ्गे कथं कौपीनशब्दः इत्यतः आह इति। नाम कौपीनशब्दः यः वर्तते सः पुरुषलिङ्गे नाम पुल्लिङ्गे कथं व्यवह्रियते इत्यतः आह तत्साधनत्वादिति। नाम तत्र कौपीनं पापम् इति खलु व्यवहृतं वर्तते, एवं किल। नपुंसकलिङ्गे दृश्यते, पुल्लिङ्गे अपि परन्तु श्रूयते, तर्हि कथं पुल्लिङ्गे इति, एवं किल कथयति। इत्यतः तत्साधनत्वादिति। मूले पश्यन्तु, तत्साधनत्वात् तद्गोप्यत्वाद्वा पुरुषलिङ्गमपि तत्सम्बन्धात् तदाच्छादनमपि कथयति। पापसाधनत्वात् पापच्छादनीयत्वाद्वा पुरुषलिङ्गे कौपीनशब्दः लाक्षणिकः इति भावः, एवं किल। नाम अत्र अभिप्रायः कः इति चेत् पश्यन्तु, अत्र पुरुषलिङ्गम् इत्यस्य कः अभिप्रायः। पुरुषलिङ्गम् इत्यस्य पुल्लिङ्गम् इति अभिप्रायः न। नाम ये शब्दगतधर्माः अस्माभिः त्रिधा पठ्यन्ते खलु, स्त्रीलिङ्गं पुल्लिङ्गं नपुंसकलिङ्गम् इति न। अत्र पुरुषलिङ्गं नाम पुरुषस्य लिङ्गं जननेन्द्रियम् इति भावः, येन गर्भाधानादि प्रजननक्रिया भवति, क्रियायाः कारणं यद्भवति, वीर्यनिषेकः अथवा मूत्रत्यागं यस्मात् इन्द्रियात् क्रियते तत् पुरुषलिङ्गम् अत्र अभीष्टम् अथवा विवक्षितं वर्तते, एवं किल इति भावः अत्र वर्तते। तर्हि पश्यन्तु, मूले पश्यन्तु, नाम एतावता कौपीनशब्दस्य तत्र कूपावतरणं पापं कौपीनं भवति इति खलु उक्तं। तर्हि तत्र उक्तम्, अग्रे पश्यन्तु, मूले एव आदौ पश्यन्तु, ततः व्याख्यानं आगच्छामः। पाप तत्साधनत्वात्, नाम तत् नाम तस्य साधनत्वात्, तस्य कस्य, पापस्य साधनत्वात्, तद्गोप्यत्वाद् वा पुरुषलिङ्गम् अपि तत्सम्बन्धात् तदाच्छादनमपि, नाम तत्साधनत्वात्, नाम तस्य पापस्य साधनभूतमपि भवति। किं, पुरुषस्य लिङ्गम्, एवं किल। तदेव वासनायाः अभिभूतः सन्, कामादिविकारस्य अभिभूतः सन्, तस्य इन्द्रियस्य सन्तृप्त्यर्थं कश्चन पुरुषः यदि पापे युक्तः भवति तर्हि सः तस्य लिङ्गस्य साधनत्वेन तत्र प्रयोगं करोति, एवं खलु। तदेव तत्साधनत्वात् तद्गोप्यत्वात्, तत्साधनत्वात् इत्येकं, तद्गोप्यत्वात् तस्य गोपनमपि क्रियते, तत् प्रदर्श्यते वा सर्वत्र, न खलु। नग्नः न तिष्ठति मानवः, पुरुषो वा। तद्गोप्यत्वात् पुरुषलिङ्गमपि अत्र कौपीनशब्दवाच्यं भवति, नाम कौपीनशब्दस्य अर्थः पुरुषस्य लिङ्गम् इत्यपि भवति। अग्रे गति तत्सम्बन्धात् तदाच्छादनमपि, तेन सह सम्बन्धः वर्तते, अर्थात् तस्य आच्छादनं येन वस्त्रेण क्रियते, तदपि तत्र कौपीनम् इत्युच्यते। तर्हि कौपीनशब्दस्य पश्यन्तु कति अर्थः ज्ञातः। पापम् इत्येकः अर्थः, पुरुषस्य गुप्ताङ्गं मूत्रेन्द्रियः इति अपरः अर्थः, लिङ्गम् इत्यर्थः। तृतीयः अर्थः तस्य आच्छादनं, नाम येन तद् आच्छाद्यते वस्त्रेण, तदपि कौपीनम् इत्युच्यते इति भावः। तदेव व्याख्याता कथयति। ननु पुरुषलिङ्गे कथं कौपीनशब्दः इत्यतः तत्साधनत्वात् कथयति, पापसाधनत्वाद् वा पापवत् आच्छादनीयत्वात् वा पुरुषलिङ्गे कौपीनशब्दः लाक्षणिकः, नाम पुरुषलिङ्गे अपि लक्षणया एतस्य अर्थः तत्र स्वीक्रियते इति भावः। ततः तत्सम्बन्धादिति तद्मूले उक्तं खलु, तदेव कथयति अग्रे। कौपीनशब्दस्य लक्ष्यपुरुषलिङ्गसम्बन्धात् तदाच्छादनवस्त्रखण्डे कौपीनशब्दः लक्षितलक्षणया प्रयुज्यते इत्यर्थः। लक्षणया तस्य आच्छादनवस्त्रं यद्भवति
तद्वस्त्रार्थे अपि कौपीनशब्दः उपयुज्यते इति भावः। सम्यक्। इति एतावान् विशेषः अस्मिन् सूत्रे तत्र भवति। अधुना वयम् अग्रिमं सूत्रं पठामः। तच्च वर्तते एवं: व्रातेन जीवति इति। तत्र व्रातेन इति एकं पदं भवति, तृतीयान्तं भवति, तृतीयाविभक्तेः एकवचनान्तं भवति। जीवति, जीवति इति क्रियापदं भवति। जीवप्राणधारणे इति अकर्मकधातोः तत्र क्रियापदं, अकर्मकधातोः लटि प्रथमपुरुषस्य एकवचने इदं क्रियापदं भवति, जीवति इति। प्रकृते गोष्ठात् खञ् भूतपूर्व इत्यस्मात् सूत्रात् खञ् इत्यनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इत्येते च अधिकाराः तत्र अनुवर्तन्ते। सम्यक्। तत्र सूत्रस्य अर्थः कर्तव्यः। व्याख्यात्र अर्थः अस्ति उच्यमानः। मूले तु उदाहरणमेव दत्तं। कथयति? व्रातशब्दात् तृतीयान्तात्। कः शब्दः? व्रात इति। कीदृशः? तृतीयान्तः। तस्मात् जीवति इत्यर्थे, जीवति इत्यस्मिन् अर्थे खञ् स्याद् इत्यर्थः। खञ् इति प्रत्ययः भवति इति तस्य अर्थो भवति। व्रातशब्दस्य अर्थः उच्यमानः वर्तते। कथयति अग्रे व्याख्याता? तत्र नानाजातीयानाम् अलब्धजीवनद्रव्याणां ये तत्र जीवनस्य द्रव्याणि न लब्धानि वर्तन्ते तादृशीनां तादृशानां नानाजातीयानां भारवहनादिकष्टकर्मजीविनां, नाम भारं वहन्ति तादृशं कष्टयुक्तं कर्म ये कुर्वन्ति, तेन कर्मणा ये जीवन्ति, तादृशानां सङ्घः व्रातः, तादृशानां समूहः, सङ्घः नाम समूहः व्रातः भवति इत्युच्यते। कथयति? तस्य यज्जीवनार्थं कष्टं कर्म तदिह व्रातम् इति भाष्यं, भाष्ये उक्तं वर्तते। तस्य यज्जीवनार्थं कष्टं कर्म, नाम कष्टेन यत् कर्म क्रियते तत् कर्म व्रातम् उच्यते। तदत्र व्रातशब्देन ज्ञातव्यम्। अस्मिन् सूत्रे यः शब्दः प्रयुक्तः तेन। कथयति अग्रे? तादृशसङ्घवाचिनः व्रातशब्दात् तस्येदम् इत्यणि। कथयति तत्र? किमुक्तं? तादृशसङ्घवाचिनः व्रातशब्दात् तस्येदम् इत्यणि। व्रातशब्दः अत्र तदीयकर्मणि विवक्षितः इति तदाशयः। नाम व्रातशब्दात् अणप्रत्ययः अत्र क्रियते। व्रातस्येदं व्रातम्, अणि सति अपि व्रातम् इत्येव भवति। अतः तदीयकर्मणि विवक्षितः इति भावः। तदाह शरीरायासेन इति मूले पश्यन्तु। व्रातेन अर्थात् शरीरायासेन, नाम शरीरस्य आयासेन, कष्टेन कर्मणा इत्यर्थः। जीवति न तु बुद्धिवैभवेन, बुद्धिवैभवेन न, शरीरायासेन जीवति। सः व्रातीनः। तत्र व्रात इत्यस्मात् शब्दात् खञ् प्रत्ययः भवति। तत्र खस्य स्थाने ईनादेशः भवति। तत्र पर्जन्यवल्लक्षणप्रवृत्या आदिवृद्धिः भवति। व्रात् ईन, व्रातीन, सुप्रत्ययः सस्य ऋत्वविसर्गे सति व्रातीनः इति प्रयोगः च तत्र सिद्धः भवति। समीचीनम्। इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। इदानीम् अग्रिमं सूत्रं पश्यामः। अग्रे सूत्रं वर्तते साप्तपदीनं सख्यम् इति। तत्र साप्तपदीनम् इति पदं प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। सख्यं, सख्यम् इति अपि प्रथमान्तं भवति।
प्रकृतसूत्रं प्रति गोष्ठात् खञ् भूतपूर्व इत्यस्मात् सूत्रात् खञ् तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इत्येतानि च सूत्राणि अत्र अनुवर्तन्ते। सम्यक्। ततः कथयति व्याख्याता सूत्रार्थं कथयति। सप्तपदशब्दात्, कः शब्दः? सप्तपद, तृतीयान्तः सः ग्राह्यः। अवाप्यं सख्यम् इत्यर्थे, सख्यम् अवाप्यम् इत्यस्मिन् अर्थे खञ् साप्तपदीनम् इति भवति इत्यर्थः। नाम साप्तपदीनम् इति रूपं भवति इति तस्य अर्थः। सम्यक्। तत्र उदाह्रियते सप्तभिः पदैः इति मूले पश्यन्तु। सप्तभिः पदैः अवाप्यते साप्तपदीनम् इति। तत्र व्याख्याता कथयति पदविक्षेपैः इति भावः। नाम सप्तपदानि विन्यस्य, नाम भूमौ संस्थाप्य प्राप्यते या मित्रता अथवा यत् सख्यं तत् सख्यं साप्तपदीनं भवति। विवाह संस्कारवेलायां सप्तपदी भवति खलु, तद्विषये अत्र उच्यते। तर्हि प्रकृते सप्तपद इत्यस्मात् शब्दात् खञ् प्रत्ययः ङत्वात् आदिवृद्धिः, ईनादेशः आदौ भवति, ङत्वात् आदिवृद्धिः साप्तपद ईन अलोपः, साप्तपद ईन, साप्तपदीन सुप्रत्ययः सस्य ऋत्वविसर्गे सति साप्तपदीनः इति न सु अं पूर्वरूपं नपुंसकलिङ्गे साप्तपदीनम् इति रूपं सिद्धं भवति। सख्युर्यः इत्यादि सूत्रपठनवेलायाम् इति सूत्रपठनवेलायां सख्यम् इति रूपं च अस्माभिः साधितम्। अतः सख्यम् इत्यस्य च अपि अर्थं वयं जानीमः इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। इदानीम् अग्रिमं सूत्रं प्रविशामः। अग्रे तत्र सूत्रम् अस्ति हय्यङ्गवीनं समुज्ञायाम् इति। तत्र सूत्रे प्रथमं पदं भवति हय्यङ्गवीनम् इति, प्रथमाविभक्तेः एकवचनान्तं भवति। समुज्ञायाम् इति सप्तम्यन्तं भवति, सप्तमी विभक्तेः एकवचनान्तं भवति। गोष्ठात् खञ् भूतपूर्व इत्यस्मात् खञ् इत्यनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इत्येतच्च अत्र अनुवर्तते। सम्यक्। कथयति व्याख्याता ह्यस् इति अव्ययं पूर्वेद्युः इत्यर्थे। पूर्वेद्युः नाम गतदिवसः, अतीतः यः दिवसः, तस्मिन् अर्थे ह्यस् इति अव्ययम् उपयुज्यते। अग्रे कथयति तत्रोत्पन्नः गोहः, तत्रोत्पन्नो गोदोहः अर्थात् गोपयः ह्यगोदोहः इत्युच्यते। नाम ह्यस्तनदिवसे यः गोदोहः प्रवृत्तः सः ह्यगोदोहः इत्युच्यते। सम्यक्। ततः कथयति तस्मात् षष्ठ्यन्तात् विकारार्थे खञ्, विकारार्थे खञ् प्रत्ययः भवति। ईनादेशे प्रकृतेः ह्यङ्गु इत्यादेशे ओर्गुणे अवादेशे आदिवृद्धौ हय्यङ्गवीनमिति भवति संज्ञायाम् इति भाष्यं, भाष्ये इदम् उक्तं वर्तते। नाम ह्यङ्गु इति शब्दात् खञ् प्रत्ययः भवति, आदिवृद्धौ ओर्गुणः अवादेशे सति हय्यङ्गवीन इति शब्दः सिद्धः भवति। खयः या ख तस्य स्थाने तु ईनादेशः भवत्येव इति भाष्ये उक्तं वर्तते। सम्यक्। तदाह ह्यगोदोहस्य इत्यादिना मूले पश्यन्तु, ह्यगोदोहस्य ह्यङ्गुः आदेशः विकारार्थे खञ् प्रत्ययः च निपात्यते।
निपातनमेव सिद्धं शब्दं हैयङ्गवीनं, परन्तु तत्र किं किं निपात्यते इति तत्र उच्यमानं वर्तते। हियङ्गुशब्दात् खञ् प्रत्ययः, ह्यगोदोहशब्दस्य हियङ्गु इति आदेशः। तर्हि खञ् सति तदेव हियङ्गु, ईन ओर्गुणः आदिवृद्धिः, हैयङ्गो ईन अवादेशः, हैयङ्गव् ईन हैयङ्गवीन इति रूपं सिद्धं भवति। सम्यक्। तत्र विकारार्थे खञ् निपात्यते, अर्थात् ह्यः यद्दुग्धं, ह्यः गोदोहः ह्यः जातः तस्मात् लब्धं यद्दुग्धं तस्य विकारः हैयङ्गवीनमित्युच्यते। तर्हि तत् किम्? नवनीतम् इति अग्रे वक्ष्यते। मूले पश्यन्तु एकवारं, हियङ्गुः इति विकारार्थे खञ् इति च निपात्यते, कथ्यते अग्रे कथयति दुह्यते इति दोहः किं? क्षीरं, क्षीरस्य नामान्तरं दोहः इति कथयति। ह्यगोदोहस्य विकारः हैयङ्गवीनम् इति भावः, हैयङ्गवीनम् इत्यस्य अयमर्थो भवति इति भावः। तर्हि तस्य विकारः कः? तस्य दुग्धस्य विकारः कः भवति? दधि अपि भवितुमर्हति, नवनीतमपि भवति, नवनीतम् इत्युक्तं। कथयति भाष्ये तु हैयङ्गवीनं घृतम् इति दृश्यते। तत्र गोः विकारार्थे, गोदोहस्य विकारत्वेन घृतं स्वीकृतं वर्तते इति भावः। कथयति तत्तु हैयङ्गवीनं स्यात् ह्यगोदोहोद्भवं घृतम् इत्यमरः। अमरकोशे अपि तत्र घृताय हैयङ्गवीनम् इत्युक्तं वर्तते। सम्यक्। नवनीताय अपि केचित् कथयन्ति, अतः मूले नवनीतम् इत्युक्तं। सम्यक्। इति एतावान् विशेषः एतत् सूत्रगतः भवति, एतत् सूत्रगतः भवति। इदानीम् अग्रिमं सूत्रम् अत्र पठामः। तच्च वर्तते एवं, तस्य च पाकमूले पील्वादिकर्णादिभ्यः कुणब्जाहचौ इति सूत्रं पठनीयं वर्तते। सूत्रस्य पदच्छेदः द्रष्टव्यः। सूत्रे प्रथमं पदं वर्तते तस्य, षष्ठ्यन्तं पदं भवति तच्छब्दस्य इति वयं जानीमः। पाकमूले इति तत्र पाकमूले इति सप्तम्यन्तं पदं भवति, सप्तमी विभक्तेः एकवचनान्तं भवति। पील्वादिकरणादिभ्यः इति पञ्चम्यन्तं पदं भवति। कुणब्जाहचौ इति प्रथमान्तं पदं भवति। पाकमूले इत्यत्र विग्रहं विचारयामः। तत्र पाकश्च मूलञ्च, पाकमूलं, तस्मिन् पाकमूले समाहारद्वन्द्वः अत्र भवति। पील्वादिकरणादिभ्यः, तत्र विग्रहः कथं? पील्वादयश्च करणादयश्च, पील्वादिकरणादयः तेभ्यः पील्वादिकरणादिभ्यः, अत्र अन्तः बहुव्रीहिः भवति। अस्य इतरेतरयोगद्वन्द्वस्य अन्तः गर्भे बहुव्रीहिः भवति, पदद्वये अपि। पूर्वपदे, पूर्वपदं पील्वादिः, तत्र पीलुः आदिः येषां ते पील्वादयः। ततश्च कर्णः आदिः येषां ते कर्णादयः, अर्थात् गणद्वयस्य विषये अत्र उच्यमानं वर्तते। तर्हि अनयोः गणयोः के के शब्दाः वर्तन्ते तदपि द्रक्ष्यामः, परन्तु प्रकृते किं किम् अनुवर्तते आदौ तच्चिन्तयामः। अत्र तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इत्येते अत्र अनुवर्तन्ते। सम्यक्। तत्र पाकमूलार्थद्वयं, नाम पाकः मूलम् इति च अर्थद्वयं तत्र उक्तं वर्तते। एवं किल? गणौ अपि द्वौ स्तः, पील्वादिः कर्णादिः। अर्थबोधकशब्दौ अपि द्वौ स्तः, पाकशब्दः मूलशब्दश्च। अतः यथासङ्ख्यानियमः अत्र प्रवर्तते। पाक इत्यस्य सम्बन्धः पील्वादिगणपठितेभ्यः पठितैः शब्दैः सह वर्तते, मूल इत्यस्य शब्दः कर्णादिगणपठितैः शब्दैः सह वर्तते। एवं प्रत्ययेषु अपि कुणब्जाहचौ,
कुणप्रत्ययः पील्वादिगणपठितेभ्यः शब्देभ्यः, जाहच् प्रत्ययः करणादिगणे पठितेभ्यः शब्देभ्यः अत्र अवगन्तव्यः। तदेव व्याख्याता कथयन्नस्ति। पाकमूले इति समाहारद्वन्द्वात् सप्तमी। पाकः परिणामः। पाक इत्यस्य अर्थः कः? परिणामः। तत्र सूत्रार्थः उच्यते व्याख्यातः। षष्ठ्यन्त्येभ्यः पील्वादिभ्यः पाके अर्थे कुणप्। करणादिभ्यस्तु मूले अर्थे जाहच् इति अर्थः। कथयति? कुणपस्तद्धितत्वात् ककारस्य नेतसंज्ञा। कुणप्रत्ययः तद्धितः वर्तते खलु, अतः लशक्व तद्धिते अतद्धिते इत्युक्तम्। अतः अस्य ककारस्य इति संज्ञा भवितुं नार्हति। जाहचस्तु जकारस्य प्रयोजनाभावान् नेतसंज्ञा। नाम जाहच इत्यत्र जकारस्य चुटु इत्यनेन यद्यपि इति संज्ञा वक्तुं शक्यते, परन्तु प्रयोजनं यत्किमपि नास्ति। अतः प्रयोजनाभावात् इति संज्ञा प्रकृते न भवति। अतः उच्चारणसामर्थ्यात् जकारः न लुप्यते इति वक्तव्यम्। समीचीनम्। अस्तु, उदाहरणानि साधनीयानि वर्तन्ते। ततः पूर्वम् अनयोः गणयोः के शब्दाः वर्तन्ते तत् पश्यामः। पील्वादिगणे तावत् पीलु, कर्कन्धु, कर्कन्धु, शमी, करीर, बल, कुवल, बदर, अश्वत्थ, खदिर इत्येते शब्दाः पील्वादिगणे वर्तन्ते पठिताः। एवमेव कर्णादिगणे शब्दाः वर्तन्ते। कर्ण, अक्षि, नख, केश, पाद, गुल्फ, भ्रू, शृङ्ग, दन्त, ओष्ठ, पृष्ठ। एतावन्तः शब्दाः तत्र कर्णादिगणे वर्तन्ते। सम्यक्। इदानीं तत्र यद् उदाहरणं प्रदत्तं वर्तते तस्य उदाहरणस्य विषये किञ्चित् पश्यामः। तयोः उदाहरणयोः विषये मूले पश्यन्तु। पीलूनां पाकः पीलुकुणः। एवं किल? पीलुशब्दः अत्र पीलुफलार्थे वर्तते। अतः पीलुकुणः इति उदाहरणं तत्र साध्यते। पीलुशब्दात् कुणप्रत्ययः, कुणपित् वर्तते। पित्करणस्य भिन्नं प्रयोजनं, तस्य कुण इति अवशिष्यते। पीलुकुण सुप्रत्ययः सस्य ऋत्वे विसर्गे सति पीलुकुणः इति सिद्ध्यति। अग्रे कर्णस्य मूलं, कर्णादिगणे पठितस्य उदाहरणं दीयते। कर्णस्य मूलं कर्णजाहं जाहच् इत्यस्य जाह इति अवशिष्यते। चकारस्य तु इति संज्ञा भवति। कर्णजाह। तस्मात् तदेव सुप्रत्ययः अं पूर्वरूपं कर्णजाहम् इति रूपं सिद्धं भवति। एवं तत्र अक्षणः मूलम् अक्षिजाहं, नखस्य मूलं नखजाहं, केशानां मूलं केशजाहं, पादस्य मूलं पादजाहं, गुल्फजाहं, भ्रूजाहं, शृङ्गजाहं, दन्तजाहं, ओष्ठजाहं, पृष्ठजाहं। एवमेव उपरि कुणपः पक्षे पील्वादिगणे पठितानां शब्दानां पीलुकुणः इति पठितं खलु। पाकः अर्थः अस्ति अत्र इत्यपि स्मर्तव्यम्। तत्र कर्कन्धूनां पाकः कर्कन्धुकुणः, शमीनां पाकः शमीकुणः, करीरकुणः, बलकुणः, कुवलकुणः, बदरकुणः, अश्वत्थकुणः, खदिरकुणः। एवम् अन्यानि अपि उदाहरणानि तत्र अस्माभिः साधयितुं प्रयोक्तुं वा शक्यन्ते इति भावः। इति एतावान् विशेषः तस्य पाकमूले पील्वादिकरणादिभ्यः कुणं जाहचौ इत्यस्मिन् सूत्रे भवति। अधुना वयम् अग्रिमं सूत्रं पठामः। अग्रे च सूत्रं वर्तते एवं। पक्षातिः इति। सूत्रे द्वे पदे स्तः। पक्षात् इत्येकं पदं पञ्चम्यन्तं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति। तिः इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति।
तस्य पाकमूले पील्वादिकरणादिभ्यः कुणब्जाः च इत्यस्मात् सूत्रात् तस्य मूले इत्यनुवर्तते। तद् ग्रन्थकारेणापि वक्ष्यते मूले एव। ततश्च तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद् वा इत्येते च अधिकाराः अत्र लभ्यन्ते। सम्यक्। मूलग्रहणमात्रमिति व्याख्याता इङ्गितं करोति। मूले उक्तं मूलग्रहणमात्रम् अनुवर्तते, नाम प्रकृते केवलं मूलग्रहणमेव अनुवर्तते इति गतसूत्रात्। चतुर्विंशं गतसूत्रं पञ्चविंशं चेदम् उदाह्रियते। नैव व्याख्याता ततः पूर्वं किमपि कथयन्नस्ति, पश्यामः। पूर्वसूत्रे पाकमूल इति समासनिर्दिष्टत्वे अपि एकदेशे स्वरितत्वप्रतिज्ञानात् इति भावः। नाम पाकमूले एव एकदेशे स्वरितत्वं वर्तते, अतः तस्यैव अनुवर्तनमत्र भवति इति भावः। तस्य इत्यप्यनुवर्तते। आम्, तस्य इत्यस्यापि गतसूत्रात् अनुवर्तनं भवति। सूत्रार्थं कथयन्नस्ति। किं पक्षशब्दात् षष्ठ्यन्तात् मूले अर्थे, मूलार्थः अत्र अपेक्षितः, तस्य अनुवृत्तिः भवति इत्युक्तमेव खलु। मूले अर्थे तिप्रत्ययः स्यादित्यर्थः। तर्हि कथं विग्रहः उदाहरणं च पक्षस्य मूलम् इत्युच्यते। तत्र पक्षः नाम कृष्णपक्षः शुक्लपक्षः इत्यपि उच्यते। येन करणेन पक्षिः डयते, सः करणेन पक्षी डयते, सः अपि पक्षः इत्युच्यते। अतः यः कोऽपि पक्षः अत्र स्वीकर्तुं शक्यते। विशेषार्थनिर्बन्धः नास्ति। विशेषार्थनिर्बन्धः अभावात् यः कोऽपि पक्षः अत्र स्वीकर्तुं शक्यते। अतः तस्य पक्षस्य मूलं पक्षतिः इत्युच्यते। यतः पक्षशब्दात् तिप्रत्ययः एतेन सूत्रेण विधीयते। पक्षातिः एतादृशः एव तिप्रत्ययः अस्माभिः पूर्वमपि पठितः भवन्तः स्मरेयुः। यदि स्त्रीप्रत्ययप्रकरणे किं योनस्तिः, तत्र योनः तिः भवति, परन्तु तत्र भिन्नः अर्थः। तत्र स्त्रीत्वविवक्षायां भवति। अत्र तु पक्षस्य मूलम् इत्यस्मिन् अर्थे पक्षतिः इति रूपं भवति। सम्यक्। इति विशेषः प्रकृतसूत्रे वर्तते इति भावः। समीचीनम्। इदानीम् अग्रिमं सूत्रम् आरभामहे। अग्रिमं च सूत्रं भवति एवं। तेन वित्तश्चुञ्चुप्चणपौ। सूत्रे तेन इति प्रथमं पदं भवति। वित्तः इति द्वितीयं पदं भवति। चुञ्चुप्चणपौ इति तृतीयं पदं भवति। तेन इत्यत्र तृतीया विभक्तिः भवति। तच्छब्दस्य तृतीया विभक्तेः एकवचनमिदं भवति। वित्तः इति विद्धातोः क्तप्रत्ययान्तः प्रयोगः, पुंसि प्रथमान्तश्च। वित्तः ज्ञातः इत्यर्थः। अग्रे कथयति, यतः विद्धातुः ज्ञानार्थे अपि भवति खलु, अतः। चुञ्चुप्चणपौ इति अग्रिमं पदं सूत्रे वर्तते। तत्र समासः नाम विग्रहः ज्ञेयः। चुञ्चुप्च चणप्च, चुञ्चुप्चणपौ इतरेतरयोगद्वन्द्वः वर्तते। प्रकृतसूत्रं प्रति तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इत्येते अधिकाराः अत्र लभ्यन्ते, आयान्ति। समीचीनम्। किं कथयति व्याख्याता इति पश्यामः। तृतीयान्तात् वित्तः इत्यर्थः सूत्रार्थं कथयन्नस्ति। तृतीयान्तात् वित्तः इत्यर्थे चुञ्चुप्चणपौ भवतः इत्यर्थः। वित्तः नाम ज्ञातः, तदेव प्रसिद्धः इति वा, अग्रे कथयन्नेव अस्ति। प्रसिद्धः इत्यस्मिन् अर्थे वा तत्र चुञ्चुप् इत्येकः प्रत्ययः, चणप् इति च अपरः प्रत्ययः भवति इति भावः। समीचीनम्। अत्र कश्चन सैद्धान्तिकः विचारः इतोपि वर्तते। सः अस्माभिः अग्रिमे पाठे विचारयिष्यते। अस्य सूत्रस्य उदाहरणानां च सिद्धिः अस्माभिः अग्रिमे पाठे तत्र करिष्यते। अद्यतनपाठस्तु तावत् अत्रैव अस्माभिः उपसंह्रियते। अत्रैव मङ्गलं कुर्मः।
मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तत्र तद्धितेषु पाञ्चमिकप्रकरणस्य अथवा भवनाद्यर्थकप्रकरणस्य अस्य अस्माकं क्रमे चतुर्थः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।